सर्वदेवताभ्यो नमः। अस्मिन् जले यं भर्गोस्वस्थापितो भव सन्निहितो भव सन्निरुद्धो भव सुमुखितो भव आं ह्रीं क्रूं यं रं रं मन्दसो। अस्मिन् जले सकल देवी देवता प्राणायः प्राणाः आं ह्रीं क्रूं यं रं रं मन्दसो। अस्मिन् जले सकल देवी देवता जीवय्या स्थिताः ॐ आं ह्रीं क्रूं यं रं रं मन्दसो। सकल मूर्तिदेवताभ्यो नमः। अस्मिन् जले सर्वेन्द्रियाणि वाङ्मनस्पकचक्षुश्रोत्रजीवा प्राणपाणि पादपायु उपस्थाने इहैव आगत्य सुखं चिरं तिष्ठन्तु स्वाहा। नमस्कार करिष्यामि पराप्राणशक्त्यै नमः नमस्कारान् समर्पयामि। अथ मूर्ति न्यासम् હવે જુઓ પુરુષોએ ચમચી પાણી લેવાનું અહીંથી જલે બેસાડી બોલાશે. શું બોલાશે સાંભળી લેજો પેલા ગુજરાતીમાં. અહીંથી